श्री गुरुचरणारविन्दाभ्यां नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। नमः सर्वेभ्यः। लोकव्युत्पत्तिबलात् क्रियायाम् एव कृतिसाध्य इष्टसाधनत्वं लिङ्गा बोध्यते इति उक्तं ग्रन्थे। लोकव्युत्पत्तिबलात् इत्युक्ते लोक इत्युक्ते साधारणव्यवधानं साधारणप्रसङ्गः। व्युत्पत्तिबलात् इत्युक्ते शक्तिबलात् क्रियायाम् एव इत्युक्ते क्रियायाम् इत्युक्ते धातोः अर्थः वर्तते खलु तत्र एव कृतिसाध्यत्व इष्टसाधनत्वं वयमपि लिङ् प्रत्ययेन तत्र शब्दबोधः भवति तदेव विषयः इति उक्तं। तादृश शब्दबोधोत्पादः लिङ्त्वेन यजधातोः उपरि प्रत्ययः लिङ्त्वम् आख्यातत्वम् इति द्वयमपि वर्तते। धर्मद्वयं तत्र वर्तते टिप् प्रत्यये एकः या यजेत इत्यत्र टिप् प्रत्यये तत्र प्रत्यये लिङ्त्वम् आख्यातत्वं द्वयमेव तत्र लिङ् प्रत्ययावच्छिन्न लिङ् प्रत्ययः किं भवति कृतिसाध्यत्व विशिष्ट इष्टसाधनात्मक इत्यर्थबोधकः। आख्यातरूप सामान्य धर्मावच्छिन्नः लिङ् प्रत्ययः किं भवति तत्र कृत्यात्मक प्रयत्नबोधकः भवति। तादृश विद्यर्थवाचकावच्छेदकं भवति लिङ्त्वं तत्र आख्यातार्थमपि विद्यते लिङ्त्वमपि तत्र वर्तते इति। लिङ्त्वेन किं बुध्यते कृतिसाध्यत्व कृतिसाध्यत्व विशिष्ट इष्टसाधनत्वं तत्र द्योतते। आख्यातार्थेन लिङ् प्रत्ययः कृत्यात्मक प्रयत्नबोधकः तत्र भवति इति उक्तम्। आख्यात सामान्य यत्नार्थकत्वे प्रमाणरूपं किम् इत्युक्ते प्रमाणरूपेण एवम् उच्यते तत्र पचति इति धातुः। पचति इत्यत्र पाकं करोति इति खलु अर्थः। तत्र विवरणदर्शनात् किं करोति इति प्रश्नः क्रियते चेत् सः पचति इति उत्तरं भवति खलु। पचति इति उत्तरात् आख्यातस्य प्रयत्नार्थकत्वनिश्चयात् इति उक्तम्। तदा रथो गच्छति इत्यत्र किं भवति इत्युक्ते अत्र चैत्रः पचति सः पचति एवं वक्तुं शक्यते। यदि रथः गच्छति इत्यादौ कथं भवति इत्युक्ते अनुकूलव्यापारे लक्षणा न तु शक्तिः। तत्र लक्षणा एव अनुकूलव्यापारे ग्रहणीयं भवति न तु शक्तिः इति भवति। व्यापारे अनुकूलत्वकथनं नाम संसर्गेण व्यापारे गमनस्य तत्र अन्यलाभः तदा च किमर्थं भवति गमन अनुकूल व्यापारवान् रथः इति तत्र अर्थः। देवदत्तः तण्डुलं पचति देवदत्तेन तण्डुलः पच्यते इत्यादौ कर्तृकर्मणोः नाख्यातार्थत्वं किन्तु तद्गत एकत्वादीनामेव तयोः आक्षेपादेव लाभः इति उक्तम्। वैयाकरणाः किं वदन्ति देवदत्तः तण्डुलं पचति इति कर्तरिप्रयोगः खलु इत्यत्र कर्तरिप्रयोगः। देवदत्तेन तण्डुलः पच्यते इत्यत्र कर्मणि प्रयोगः। अत्र कर्तरि कर्मणि च शक्तिः वर्तते इति वैयाकरणाः। कर्त्रादेः अनभिहितत्वे देवदत्तपदस्य उत्तरं तृतीय। यदि तत्र कर्ता तत्र अनभिहितः भवति यत्र देवदत्तेन तण्डुलः पच्यते इति कर्मणि प्रयोगः भवति कर्मणः तत्र प्राथमिकं न तु कर्तुः। तत्र कर्त्रादेः अनभिहितत्वे देवदत्तपदोत्तरं किं भवति तृतीयायाः तण्डुलपदस्य उत्तरं द्वितीयायाः प्रयोगः इति ग्रन्थकारः किं वदति कर्तृकर्मगत एकत्वादीनामेव आख्यातार्थत्वं बोध्यते। कर्ता एकः वा या कर्ता द्वयं तत्र अस्ति वा अथवा बहुकर्तृकं वा इति कर्तृकसङ्ख्यात्वं वर्तते खलु। कर्तृकर्मगत एकत्वादीनामेव आख्यातार्थत्वं तत्र बोध्यम् इति उक्तम्। कर्तृकर्मणोः तत्र आख्यातवाच्यत्व व्यवच्छेदः। आख्यातार्थसङ्ख्या अनन्वितार्थकस्यैव तृतीयान्तः। यदि आख्यातार्थ तत्र संख्या अनन्विता भवति तत्रैव तृतीयान्तः अपि च द्वितीयान्ततायाः प्रयोजकत्वम्। तयोः इत्युक्ते कर्तृकर्मणोः आक्षेपात् एव
आख्यातार्थ संख्यान्वितार्थक प्रथमांत पदमांत पदत्वादेव अतः देवदत्तेन तण्डुलः पच्यते प्रथमांत पदत्वादेव लाभः बोधः जायते कर्ता वा कर्मा वा तत्र आख्यातार्थः न भवति किन्तु तयोः कर्तृकर्मणोः आख्यातार्थ संख्यान्वितार्थक प्रथमांत पदात्वादेव तत्र अन्वयलाभः इति वाक्यम् प्रचेदीत्यादौ धातोः एव प्रकर्षे शक्तिः उपसर्गाणां द्योतकर्तव्यमेव न तत्र शक्तिः अस्ति इति ग्रन्थे यदि वयं उदाहरणार्थं कृधातुः स्वीकुर्मः तत्र उपसर्गाः कृधातुः यदि उपसर्गाः युज्यन्ते तदा किं किं भवति इति अत्र पश्यामः आहारः विहारः संहारः प्रहार उपहार परिहार इत्यादिकं भवितुम् अर्हति अत्र एकैकस्य एकैकः अर्थः आहारस्य अन्यदर्थः अन्यः अर्थः विहारस्य अन्यः अर्थः संहारस्य अन्यः अर्थः प्रहारस्य अन्यः अर्थः उपहारस्य अन्यः अर्थः परिहारस्य अन्यः अर्थः केन बोध्यते अर्थभेदः कुत्र धातुना भवति वा अतः अथवा उपसर्गेण वा यदि धातोः एव अर्थभेदः भूधातोः एव एतानि अर्थानि एताः अर्थाः दृश्यन्ते एते अर्थाः दृश्यन्ते तथा तु तत्र उपसर्गाणां शक्तिः अस्ति वा धातोः शक्तिः अस्ति इति तेषां विषयः तत्र अत्र अर्थभेदः धातुना वा उपसर्गेण वा यदि धातोः अर्थभेदः सर्वभेदार्थः एकस्मिन् संवेदौ प्रतीयते इति संशये धातोः एव प्रकर्षे शक्तिः धातोः प्रकर्षे धातोः एव शक्तिः अन्यथा उपसर्गाणां तत्र शक्तिः नास्ति केवलं द्योतकत्वमेव वर्तते इत्यपि ग्रन्थकारेण उक्तम् पदार्थज्ञानस्य परमप्रयोजनम् एवम् एतदेव आख्यातार्थत्वे वर्तते धन्यवादः।